व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं षष्ठाध्यायस्य तृतीयपादस्य विचारः प्रचलति। अद्य पुंवत्कर्मधारय जातीयदेशेषु अथ च घरूपकल्पचेलड्ब्रूव गोत्रमतहते शून्यो नेकाचो ह्रस्वा इति सूत्रस्य च विचारः जायमानं वर्तते। पूर्वं काशिकादृष्ट्या अनन्तरं महाभाष्यदृष्ट्या विचारः भवति। पुंवत्कर्मधारय जातीयदेशीयेषु इति सूत्रविषये काशिकाकारः कथयति यत् कर्मधारये समासे जातीय देशीय इत्येतयोश्च प्रत्यययोः भाषित पुंस्कादनु स्त्रियाः पुंवत् भवति। अत्र एतस्य सूत्रस्य पूर्वम् आवश्यकता का वर्तते? यतोहि इतः पूर्वं यत् सूत्रमस्ति तावत् पुंवत् स्त्रियाः पुंवत् विषया पुंवत् भाष्युष्कादनु समानाधिकरणी स्त्रिया मपूर्णी प्रियादिषु इति सूत्रेण अत्र तु पुंवद्भावस्य स्थिति वर्तते एव। पुनः एतत्सूत्रं पुंवद्भावार्थं पुंवत्कर्मधारीय जातीयदेशीयेषु इति सूत्रं कथं लिखितम् इति प्रश्नः उदेति। तस्य विषये काशिकाकारः स्वयमेव कथयति प्रतिषेधार्थः अयम् आरम्भः। किं तात्पर्यम् एतस्य? यतोहि पुंवद्भाव विधायकस्य सूत्रस्य बाधकानि एतानि सूत्राणि सन्ति। नकोपधायाः संज्ञा पूरण्योश्च वृद्धिनिमित्तस्य तस्यारक्त विकारे अथ च स्वांगाच्चेतो मानिनि जातेश्च। एतानि सूत्राणि पुंवद्भावस्य निषेधकानि सन्ति। अतः पुंवद्भाव निषेधस्य निषेधार्थम् एतत्सूत्रं प्रवर्तते। अतएव काशिकाकारः कथयति प्रतिषेधार्थः अयम् आरम्भः। एतत्सूत्रं केवलं कर्मधारय समासे एव प्रवर्तते। तत्रापि जातीय प्रत्यये परे देशीय इति प्रत्यये परे च। एवं भूतः यः शब्दः भाषित पुंस्कात् पुंस्कः वर्तते अनुं च वर्तते। भाषित पुंस्कात् अनुं स्त्रियाः पुंवत् भवति। एतत्सूत्रस्य आवश्यकता एतदर्थमेव। नकोपधायाः इति निषेधसूत्रम् उक्तम्। तत्रापि एतस्य सूत्रस्य प्रवृत्तिर्भवति। अर्थात यत्र कुत्रापि कोपध शब्दोऽपि वर्तते किन्तु जातीय प्रत्यये परे अथ च देशीय प्रत्यये परे पुंवद्भावं विदधाति। यथा पाचक वृंदारिका पाचक जातीय पाचक देशीय। अत्र पाचक शब्दः कोपधः वर्तते। फलतः तत्र नकोपधायाः इति सूत्रेण
अत्र निषेधः प्राप्यते। तथापि अत्र कर्मधारय समासे जातीये प्रत्यये देशीये प्रत्यये च परे अनेन सूत्रेण पुंवद्भावः अत्र विधीयते। यदा पाचिका चासो वृंदारिका इति पाचक वृंदारिका, अतिशया पाचिका इति पाचक जातीया, अतिशया अत्र एवं एवत्र अल्पा पाचिका इति पाचक देशीया एवं रूपेणापि तत्र विग्रह भवितुमर्हति। तो अत्र पाचक वृंदारिका पाचक जातीया पाचक देशीय इत्र सर्वत्र नोकोपधा इति सूत्रेण निषेधः प्राप्तः आसीत् पुंवद्भावस्य। पूर्वसूत्रेण प्राप्तं यत् यः प्राप्तः यः पुंवद्भावः तस्य निषेधं विधातु नोकोपधायाः। किन्तु तदपि सूत्रं प्रबाध्य कर्मधारय विषये जातीय प्रत्यय परे देशीय प्रत्यय परे च एतत् अनेन सूत्रेण पुंवद्भावः विधीयते। तेन पाचक वृंदारिका पाचक जातीया पाचक देशे भवति। एवं संज्ञा पूरण्योश्च इत्युक्तं वर्तते। संज्ञा विषये पूरणी प्रत्यांत विषयेपि पुंवद्भावस्य निषेधः भवति। यो तत्सूत्रं यथा कथयति यत् संज्ञायाः पूरण्याश्च स्त्रियः पुंवद्भावः न भवति। दत्ता भार्या सुप्ता भार्या दत्ता पाशा सुप्ता पाशा इत्यादि। किन्तु अत्र तत्रापि भवति। अत्र दत्तर वृंदारिका दत्ता चासो वृंदारिका इति दत्त वृंदारिका, अल्पा चासो दत्ता इति अल्पजातीया, अल्पा चासो दत्ता इति दत्तदेशीया, अत्र सर्वत्रापि भवति। एवं पूर्ण प्रत्यांत यथा पंचम इति शब्दः, पंचमी चासो वृंदारिका, अल्पा पंचमी इत्यादि विग्रहे सर्वत्र अत्र पूर्ण प्रत्यांत शब्दः अत्र पंचमी इति वर्तते। अत्रापि कर्मधारय विषये जातीय प्रत्यय विषये देशीय प्रत्यय विषये अत्र पुंवद्भावो भवति। पुंवत् कर्मधारय जातीय देशीयेषु इति सूत्रेण। एवं वृद्धिनिस्तद्धता तदितस्यारक्त विकारे इत्यत्रापि विषये यथा स्रौघ्न जाते स्रौघ्नी चासो तत्र क्षमताम् अल्पा स्रौघ्नी इति सौघ्न जातीय सौघ्न देशीय, अत्रापि वृद्धिनिमित्तस्थता सरक्त विकारे इति निषेध सूत्रं प्रबाध्य अनेन सूत्रेण अत्र पुंवद्भावः भवति। तेन स्रौघ्न जातीया इति भवति, स्रौघ्नी जातीया इति न भवति पुंवद्भावत्वात्। एवं स्वाङ्गाच्चेतो मानिन् इति सूत्रं वर्तते। स्वाङ्गात् उत्तरः यः ईकारः तदन्तायाः स्त्रियाः पुंवद्भावः न भवति इति निषेधसूत्रं कथयति। किन्तु एतत् सूत्रं तत्रापि करोति। यथा श्लक्षणमुख वृंदारिका श्लक्षणमुख जातीया श्लक्षणमुख देशीया, अत्र श्लक्षणमुख इति तत्र स्वाङ्गवाची शब्दः वर्तते। अत्रापि श्लक्षणमुखा चासो वृंदारिका इति श्लक्षणमुख वृंदारिका अत्रापि पुंवद्भावो भवति। तस्य निषेधः न भवति ते पूर्वसूत्रेण। एवं जातेश्च इति सूत्रं वर्तते। जातिवाची यः शब्दः स्त्रियां वर्तते सः पुंवद्भावं न लभते। किन्तु एतत् सूत्रं तत्रापि करोति। यथा कठा चासो वृंदारिका अल्पा काठीया इति कठजातीया कठदेशीया। एवं अत्र बोध्यम् यह शब्दः पुल्लिंगेऽपि कथितः वर्तते स्त्रीलिंगेऽपि कथितः वर्तते तत्रैव पुंवद्भावः भवति। यह शब्दः नित्यस्त्रीलिंगः तत्र पुंवद्भावः न भवति। यदा खट्वा शब्दः नित्यपुल्लिंगः वर्तते नित्यस्त्रीलिंगः वर्तते तत्र पुंवद्भावः न भवितुमर्हति। अतएव उक्तं भाषित पुंस्कादेव अनुंग इत्यस्मादेव तेन खट्वा वृंदारि खट्वा चासो वृंदारि खट्वा वृंदारि अत्र पुंवद्भावः न भवति। एवं ब्रह्मबन्धूश्चासो वृंदारिका ब्रह्मबन्धु वृंदारिका अत्रापि उङ्गः सत्त्वात् अत्रापि पुंवद्भावः न भवति। अनुङ् इति निषेधः सर्वत्र प्रवर्तते पुंवद्भाव विषये। अत्र कानिचित् वार्तिकानि विकसितानि सन्ति। तत्र एकं वाक्यं वार्तिकं वर्तते कुक्कुट्यादीनाम् अण्डादिषु पुंवद्भावो वक्तव्यः। कुक्कुट्याः अण्डं कुक्कुटाण्डम्। अत्रापि
कुकुट्यादीनाम् अंडादिषु परेषु कुकुट्यादीनाम् अत्र पुंवद्भावः भवति। कुकुट्याण्डं कुकुटाण्डम् अत्र पुंवद्भावः भवति। मृग्याः पदं मृगपदं, मृग्याः क्षीरं मृगक्षीरं, काक्याः सावः काकशावः, अत्र सर्वत्र पुंवद्भावः भवति तत्र अंडादिषु परेषु। नवा स्त्री पूर्वपदस्य विवक्षितत्वात् अत्र अस्त्री पूर्वपदस्य विवक्षितत्वात्। स्त्रीत्वेन विना पूर्वपदार्थः अत्र जाति सामान्येन विवक्षितः। स्त्रीत्वेन विना अत्र पूर्वपदार्थः कथं भूतः विवक्षितः? जाति सामान्येन विवक्षितः। तो जाति सामान्येन विवक्षितत्वात् अत्र स्त्री अस्त्री पूर्वस्य नवा स्त्री पूर्वपदस्य अस्त्री पूर्वपदस्य न भवति। स्त्रीत्वेन विना पूर्वपदार्थः अत्र जाति सामान्य विवक्षितः तत्र भवति कार्यम्। अतएव मृगी इत्यत्रापि क्रियते, कुकुट इत्यत्रापि क्रियते। पुंवद्भावात् ह्रस्वत्वं खिद्घादिषु विप्रतिषेधः। अर्थात् यत्र खित् प्रत्ययः यत्र घ प्रत्ययः तत्रापि पुंवद्भावात् ह्रस्वत्वं पुंवद्भावात् सतः तत्र ह्रस्वः भवति। यथा आत्मानं कालीं मन्यते इति कालीं मन्य तत्र खच् प्रत्ययः। एवं आत्मानं हरिणीं मन्यते या सा हरिणीं मन्य अत्रापि ह्रस्वः भवति, पुंवद्भावः न भवति। एवं पट्वितरा अतिशयेन पट्वी या सा पट्वितरा, पट्वितमा पट्विरूपा रूप प्रत्यय, कल्प प्रत्यय पट्विकल्प, क प्रत्यय पट्विका मृद्विका, अत्र सर्वत्र ह्रस्वः भवति। पुंवद्भावात् ह्रस्वत्वं खिद्घादिषु भवति इति उक्तम्। इहेड बिड दरद पृथु उषिज इत्येते जनपद शब्दाः क्षत्रियवचनाः। इड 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 तत्र इडबिड शब्दः, दरद शब्दः, पृथु शब्दः, उषिज शब्दः, एते जनपद शब्दाः। जनपदवाचनापि सन्ति, क्षत्रियवाचकाः अपि सन्ति। क्षत्रियवचनः क्षत्रियः उच्यते अनेन क्षत्रियवचनः। तत्र तद्राज प्रत्ययस्य स्त्रियां तद्राज प्रत्ययस्य स्त्रियां अतश्च इति सूत्रेण लुकि कृते इडविड वृन्दारिका अत्र समासः भवति। इडबिड चासो वृन्दारिका इति वृन्दारिका अत्र विग्रह कृत्वा एवं भूतः समासः अत्र भवति। तत्र पुंवद्भावेन ऐडविडादयः पुं शब्दाः क्रियन्ते। पुंवद्भावेन ऐडविड शब्दाः तत्र पुं शब्दाः अर्थात् पुल्लिङ्गाः पठ्यन्ते। तेन ऐडविड वृन्दारिका ऐडविडी चासो वृन्दारिका इति ऐडविड वृन्दारिका अत्र पुंवद्भावेन ऐडविड इति भवति। एवमेव उषिज शब्दः उषजः अपत्यं स्त्री औषजी पुंवद्भावे तत् औषजी चासो वृन्दारिका औषज वृन्दारिका तो पुंवद्भावः भवति। एवं दारद शब्दः दरदः अपत्यं या सा दारदा दारदा चासो वृन्दारिका इति विग्रहे अत्र अनेन सूत्रेण अत्र पुंवद्भावे से दारद वृन्दारिका। एवं पार्थी चासो वृन्दारिका इति पार्थिव पृथोः अपत्यं स्त्री पार्थी पार्थी चासो वृन्दारिका पार्थिव वृन्दारिका अत्र पुंवद्भावः भवति। एवं एतस्य सूत्रस्य अत्र व्याख्यानं विहितं वर्तते काशिका ग्रन्थे। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः एतद् विषये कीदृशं स्वीयं व्याख्यानं प्रस्तौति। प्रथमः एव प्रश्नः भवति यत् कर्मधारय विषयेपि स्त्रियाः पुंवद्भाषे पुस्तकादनु स्त्रियाम पूर्णी प्रियादिषु इत्यनेन सूत्रेण अत्र पुंवद्भावः स्यात्। इदम् अपरं पुंवत् कर्मधारय जातीय देशीयेषु इति सूत्रं किमर्थम् उपदिष्टं वर्तते, का आवश्यकता वर्तते तत्सूत्रस्य। किमर्थमिति उच्यते न सामान्येन सिद्धं सामान्येनैव सूत्रेण अत्र सिद्धं भवति। किमर्थम् एतत् सूत्रं पृथक्तया विशेषेण उक्तं वर्तते इति मत्वा प्रश्नः। भाष्यकारः एतस्य सूत्रस्य प्रयोजनं प्रस्तौति। पुंवत् कर्मधारये प्रतिषिद्धार्थः अयं यत्नः न कोपधायाः
तत्र सूत्राणि कथितानि सन्ति। तेषां सूत्राणां प्रतिषेधार्थम् एतत् सूत्रं पुंवद्भावार्थम् उपदिष्टं वर्तते। न कोपधाया इत्युक्तं तत्रापि पुंवद्भावो भवति। कारिका चासौ वृन्दित कारक वृन्दारिका कारक चासौ तत्र अल्पा कारिका इति कारक जातीया कारक देशीया एवं संज्ञा पूरण्योश्च इति विषये अत्रापि पुंवद्भावस्य यः प्रतिषेधः सः कर्मधारे विषये जातीय प्रत्यय विषये देशीय प्रत्यय विषये निषिद्धते। दत्ता चासौ वृन्दारिका दत्त वृन्दारिका दत्त जातीया दत्त देशीया पंचमी चासु वृन्दारिका इति पंचमी वृन्दारिका पंचम वृन्दारिका पंचम जातीया पंचम देशीया एवं वृद्धिस्तरक्त विकार इति सूत्रेणापि यः पुंवद्भावस्य निषेधः तस्या बाधनं करोति। श्रोग्नि चासु वृन्दारिका श्रोग्न वृन्दारिका श्रोग्न जातीया श्रोग्न देशीया एवं स्वांगाच्चेतो मानिनि इति यत् सूत्रमुक्तं तत्र विषयेऽपि पुंवद्भावः अत्र भवति तं निषेधशास्त्रं प्रबाध्य। श्लक्षण मुखी चासु वृन्दिका श्लक्षण मुख वृन्दारिका श्लक्षणमुख जातीय श्लक्षणमुख देशीया एवं जातेषु इति सूत्र विषयेऽपि एतत् निषेधशास्त्रं तत्र निषेधशास्त्रस्य निषेधकं शास्त्रम् एतत् प्रवर्तते अर्थात् तस्य कार्यस्य प्रतिप्रसवं विदधाति। तो अत्र कठी चासु वृन्दारिका कठी अत्र जाति विशेष कठत्व जाति विशिष्टा स्त्री कठी तत्र कठी वृन्दारिका कठी चासु वृन्दारिका कठ वृन्दारिका कठ जातीया कठ देशीया। तो एवं अर्थम अत्र नकोपधा इत्यारभ्य जातेश्च इति यावत् यानि सूत्राणि पुंवद्भाव निषेधकानि सन्ति तानि प्रबाध्य कर्मधारय विषये जाते प्रत्यय परे जातीय प्रत्यय परे देशीय प्रत्यय परे पुंवद्भावः यथा स्यात् तदर्थम् एतत् सूत्रम् उपदिष्टं वर्तते पुंवत् कर्मधारय जातीय देशीयेषु इति। अग्रे तावत् वार्तिकं पठ्यते कुक्कुट्यादीनाम् अंडादिषु पुंवद्वचनम् कुक्कुट्यादीनाम् पुंवद्भावः भवति अंडादिषु परेषु। अत्र यथा कुक्कुट्याहण्डं कुक्कुटाण्डं मृग्याः पदं मृगपदं काक्याः शावः काकशावः अत्र सर्वत्र षष्ठी समासः अनेन सूत्रेण वार्तिकेन अत्र पुंवद्भावः भवति। नवा स्त्री पूर्वपद विवक्षितत्वात् नवा वक्तव्यम् एतस्य आवश्यकता एव नास्ति। एतत् शास्त्रं कथं किं कारणम् अस्त्री पूर्वपद विवक्षितत्वात् अस्ति स्त्री भिन्न पूर्वपदस्य विवक्षितत्वं वर्तते अर्थात् अत्रापि कुक्कुटस्य अंडं कुक्कुटांडं मृगस्य पदं मृगपदं काकस्य शावः काकशावः एवं रूपेण अत्र विवक्षितं वर्तते। स्त्री प्रत्ययान्तः एव शब्दः भवेत् इति न अस्त्री पूर्वपद विवक्षितत्वात् स्त्री पूर्वपद विवक्षितं नास्ति नात्र स्त्री पूर्वपदं विवक्षितं किं तर्हि अस्त्री पूर्वपद विवक्षितम् उभयोः अंडम् उभयोः पदम् उभयोः शावः यतः अंडम् उभयोः भवति पुरुषस्य भवति स्त्रियः अपि भवति उभयोः सम्मेल्य तत्र अंडस्य उत्पत्ति इति मत्वा एवं वेद मृग्याः पदम् इत्यत्रापि मृग्याः पदं भवति मृगस्य पदं भवति इति उभयवात्मकत्वात् मृगपदम् इत्यत्रापि एवमेव शावः उभयोर्भवति काकस्य भवति काक्याः अपि भवति इति कृत्वा अत्र ऐस्त्रीपूर्वपदं मत्वा इत्थम् अत्र उक्तं किं तर्हि ऐस्त्रीपूर्वपदं विवक्षन्तु उभयोः अंडम् उभयोः पदम् उभयोः शावः यद्यपि तावत् अत्रैतत् शक्यते वक्तुं किन्तु यत्र तथा भूतम् उत्तरपदं वर्तते यत्र उभयोः ग्रहणं संभवं नास्ति। कुत्र यथा मृग्याः क्षीरं मृगक्षीरं तो मृग्याः क्षीरं तत्र मृगस्य न भवति मृग्या एव भवति तो अत्र उभयोः मृगपदेन ग्रहणं कथं भवितुमर्हति। अतः कुक्कुट्यादीनाम् अंडादिषु पुंवद्वचनम् इति वचनं करणीयमेव एतदर्थं। तदा उच्यते अत्रापि नवा स्त्री पूर्वपद विवक्षितत्वादित्येव अत्र अस्त्री पूर्वपदस्य अविवक्षितत्वादेव अस्त्री पूर्वपदस्य विवक्षितत्वादेव अत्रापि सिद्धं भवति। प्रश्नः भवति कथं पुनः सतो नाम अविवक्षा स्यात्। यदा स्त्रीलिंग शब्दः तत्र वर्तते एव
तस्यैव संबंधे सति क्षीरस्य इति उत्तरपदस्य उपपत्तिः भवितुमर्हति तर्हि विद्यमानस्य अविवक्षां कथं कर्तुमर्हति भवान् इति प्रश्नः। तदा उच्यते सतोपि अविवक्षा भवति, अर्थात् विद्यमानस्यापि अविवक्षा भवति। कथमिति? यथा अलोमिका एडका अनुदरा कन्या, यद्यपि अल्पाः एव तत्र रोमविशेषाः वर्तन्ते, तदापि तत्र रोमास्तु सन्त्येव। तो अल्पा लोमिका इति अलोमिका इति मत्वात्र अलोमिका एडका, उदरं तु सर्वस्य भवति, सर्वस्याः भवति। उदरं विना शरीरस्य रक्षणमेव न भवितुमर्हति। तदापि अनुदरा कन्या इति उच्यते। अविद्यमानम् उदरं यस्याः सा अनुदरा कन्या कथं भवितुमर्हति? अनुदरा नाम अत्र तत्र नय शब्दः अल्पाक्षरे वर्तते। तो अल्पाक्षरे सत्व तत्र अल्पार्थे सत्वात् तत्र अल्पा अनुदरा तत्र अनुदरा इत्यत्र अविद्यमान उदरम् अर्थात् अल्पम् उदरम् अस्ति, अस्याः इति अनुदरा कन्या इत्युच्यते। एवं अशतश्चापि विवक्षा भवति। यः विद्यमानः नास्ति तस्यापि विवक्षा भवति। यथा समुद्रः कुण्डिका विन्ध्यो वर्धितकम्, अत्र असदेव समुद्रत्वं कुण्डिकायां, कुण्डिकायां तत्र समुद्रः न भवितुमर्हति। तस्य समुद्रस्य अतीव विशालं क्षेत्रं, कुण्डिकायाः अल्पं क्षेत्रं वर्तते। कुण्डिकायां समुद्रस्य स्थितिः कथं भवितुमर्हति? अतः अविद्यमानस्यापि असदेव समुद्रत्वं कुण्डिकायाम् इति असत्कुण्डिकात्वं समुद्रे आरोप्य अत्र समुद्रः कुण्डिका इति प्रयोगः तत्र भवति। एवं विन्ध्यो वर्धितकम् इत्यत्रापि तथैव भवति। अग्रे तावत् अपरं वार्तिकं पठ्यते। अग्नेरीत्वाद् वरुण वृद्धिर्विप्रतिषेधेन, अग्नेः ईत्वात् वरुणस्य वृद्धिर्भवति विप्रतिषेधेन। अग्नेः ईत्वस्य अवकाशः भवति। अग्निशोमौ माडवकौ इत्यत्र अग्निशोमौ इति तत्र अत्र अग्नि इत्यत्र ईत्वं भवति। तेन अग्निसोम, अग्निश्च सोमश्च इति वस्तुतः अग्निसोमौ इति करणीयम्। तदापि अत्र किं भवति? ईत्वं भवति। इद् वृद्धौ इत्यनेन अत्र ईत्वं जायते, तेन अग्निशोमौ इति जायते। अत्र विषये उभय विषये इह उभयं प्राप्नोति। अग्निवारुणीम् अनड्वाहिम् आलभेत्। अत्र अग्नि इत्यत्रापि ईत्वस्य प्राप्तिः वर्तते। एवं वृद्धे अपि श्रीवारुणी इत्यत्र वर्तते। अग्निवारुणीम् अनड्वाहिम् आलभेत्। अत्र किं भवेत्? अत्र ईत्वं वा स्यात् वृद्धिर्वा स्यात् इति प्रश्नः भवति। तदा उच्यते वरुणस्य वृद्धिर्भवति विप्रतिषेधेन। वरुणशब्दस्य वृद्धिर्भवति परत्वा तत्र वृद्धिः क्रियते इति। अतएव अत्र अग्निवारुणीम् अनड्वाहिम् आलभेत्। वरुणस्य वृद्धिर्भवति, अग्निवारुणीम् अनड्वाहिम् विप्रतिषेधेन। अत्र अग्निवारुणी इति न भवति, ह्रस्वः न भवति। ननु अतएव अत्र नागेश कैयटः अपि एतद्विषये किञ्चित् विचारयति। कथयति उभयत्र वायोः प्रतिषेधो वक्तव्यः इति अनङ् न भवति। वायुवरुणौ देवता अस्य शास्त्रे देवता इति सूत्रेण अत्र अण् प्रत्ययः। देवता द्वन्द्वे च इति सूत्रेण उभयपदवृद्धिर्भवति। एवम् अग्निवारुणी इत्यत्रापि अत्र ईद् वृद्धौ इति सूत्रस्य अपवादः अत्र ईत्वं विधीयते। ततो अपवाद विषयापेक्षणात्
नास्ति यत्र अंतरंग वीर्यस्तुत्रम इति अत्र अंतरंग बहिरंग भावस्य निषेधः कृतः परत्वात् तत्र कार्यं भवति इत्युक्तं वर्तते। अतएव अग्रे कार्ये उच्यते नैष युक्तः विप्रतिषेधः। यः विप्रतिषेधः अत्र कथितः स न भवितुमर्हति। कथमिति द्विकार्ययोगः विप्रतिषेधः। द्वयोः कार्ययोः यदा प्राप्तिर्भवति तदा विप्रतिषेधः भवति। यथा उक्तं वर्तते विप्रतिषेध विषये अन्यत्र लब्धावकाशयोः एकस्मिन् प्रयोगे उभय तत्र युगपत् प्रवृत्ति स विप्रतिषेधः। नात्र एकः द्विकार्ययुक्तः। कथम् अग्नेः ईत्वं वरुणस्य वृद्धिः। अत्र ईत्वस्य उद्देश्यम् अन्यत्, वृद्धेः उद्देश्यम् अन्यत्। एकस्मिन् एव स्थले उभयोः प्राप्तिर्नास्ति। तो भिन्न स्थले भिन्न शास्त्रयोः प्राप्तिर्वर्तते इति बोध्यते। अतः अत्र विप्रतिषेधः न कथं भवितुमर्हति। तदा उच्यते एवं नास्ति भो, द्विकार्ययोगः विप्रतिषेधः इति अवश्यं नास्ति। तर्हि किम् असम्भवो विप्रतिषेधः भवति। स च अत्र अस्ति असम्भवः। कः असौ असम्भवः प्रश्नः भवति। कथं भूतः असम्भवः वर्तते यद्विषये भवान् कथयति। अग्नेः ईत्वम् अभिनिर्वर्तमानं वरुणस्य वृद्धिं बाधते। अर्थात यदा अग्नि शब्द से ईत्वं भवति तदा तत् ईत्वं वरुणस्य वृद्धिं बाधते। वरुणस्य वृद्धेः अभिनिर्वर्तमान अग्नेः ईत्वं बाधते। यदा पूर्वं वरुणस्य तत्र वृद्धिः क्रियते तो अत्र अभिनिर्वर्तमाना वृद्धिः अग्नेः ईत्वमपि बाधते। एवं एतस्य तात्पर्यं वर्तते। तो एवं असंभवे विप्रतिषेधः भवति। तो सति असंभवे युक्तः विप्रतिषेधः अर्थात ईत्वं बाधते। इति वृद्धौ इति सूत्रेण ईत्वं बाधते। अग्रे तावत् अपरं वार्तिकं वर्तते। किंच तद्वार्तिकम् पुंवद्भावाद् ह्रस्वत्वं खिद्धादिकेषु। खिदादि प्रत्यय विषये पुंवद्भावात् केवलं ह्रस्वः विधीयते। पुंवद्भावात् ह्रस्वत्वं भवति प्रषेधे। पुंवद्भावस्य अवकाशः पटुभार्या मृदुभार्या। खित प्रत्ययस्य अवकाशः भवति कालिं मन्यः हरिणीं मन्यः। इह उभयं प्राप्नोति। कालिं मन्यः हरिणीं मन्यः इत्यतः आत्मानं कालीं मन्यते या आत्मानं हरिणीं मन्यते या सा अत्र पुंवद्भावस्तु भवति। पुंवद्भावेन किं भवति अत्र ह्रस्वः भवति। कालीं मन्यः हरिणीं मन्यः इत्यतः ह्रस्वः भवति प्रश्यतेन। घादिषु नद्याः ह्रस्वः भवति। यथा अर्थ नर्तकितरा नर्तकितम अत्रापि ह्रस्वः भवति। घरूप इत्यादि सूत्राणि अग्रे तत्र सूत्रम् आगमिष्यति। पुंवद्भावस्य अवकाशः दर्शनीयतरा दर्शनीयतमा पट्टितरा पट्टितमा अत्र उभयोः प्राप्नोति। अत्र ह्रस्वः भवति विप्रतिषेधेन ह्रस्वो भवति विप्रतिषेधेन। के ह्रस्वो भवति इत्यस्य अवकाशः नर्तिककात् कौ प्रत्यय विषये सांगाच्चेतो मानिन् इति। एवमपि ग्रामणीतरः सेनानीतरः अत्रापि प्राप्नोति। तर्हि तदा उच्यते स्त्रियाम् इति वर्तते। स्त्री विषये तत्र भवति। अत्र ग्रामणी शब्दः सेनानी शब्दः त्रियः निघटकः ईकारः सा गीप विषयकः ईकारः नास्ति। अतः अत्र न प्रवर्तते। तम अत्र एतस्य सूत्रस्य विषये विचारः अत्र सञ्जातः। अग्रे तावत् तत्रैव अपरः अपि विचारः प्रवर्तते। पुंवद्भावस्य अवकाशः अत्र दारदिका। ह्रस्वस्य अवकाशः नर्तकिका। अत्र पट्टिका मृद्विका अत्र उभयोः प्राप्तिर्भवति। अनेन ह्रस्वः विधीयते। ह्रस्वत्वं भवति विप्रतिषेधे।
अथ इदानीं ह्रस्वते कृते पुनः प्रसंग विज्ञानात् पुंभावः भवति न वा भवति इत्येव प्रश्नः भवतु नाम ह्रस्व सति ह्रस्वे पुंवद्भावः स्यात् तर्हि ह्रस्वे सति पुनः पुंवद्भावः कथं न प्रवर्तते इति काचन जिज्ञासा जायते। तद्विषये अत्र शास्त्रकारः कथयति अतिदानीं ह्रस्वत्वे कृते पुनः प्रसंग विज्ञानात् पुंभावः कस्मात् न भवति तदा उच्यते सकृत गतौ विप्रतिषेधे यद बाधितम तद बाधितमेव। यदा एक बारम विप्रतिषेधेन यद बाधितम तत् सर्वदैव बाधितमेव भवति पुनः तत्संप्राप्तिर्न भवति इति मत्वा अत्र पुनः पुंवद्भावः ह्रस्वे सति न भवति इति अत्र उक्तमस्ति। तो इत्थम एतस् सूत्रस्य विचारः संजातः। अग्रे सूत्रं वर्तते घरूप कल्प चेलट भ्रुव गोत्र मतः तेषु न्योनेकाचे ह्रस्व। एतस् सूत्रस्य विषये काशिकाकारः कथयति घ प्रत्ययः रूप प्रत्ययः कल्प प्रत्ययः चेलट प्रत्ययः भ्रुव प्रत्ययः एवं तत्र ब्रू शब्दः ब्रुव शब्दः गोत्र शब्दः मत शब्दः हत शब्दः। तो घ तत्र घ संज्ञक प्रत्ययः तरप प्रत्ययः तम प्रत्ययः रूप प्रत्ययः कल्प प्रत्ययः चेलट प्रत्ययः ब्रुव शब्दः गोत्र शब्दः मत शब्दः हत शब्दः इत्येतेषु परेषु यद भाष्यस्मुस्कम् तस्मात् परः ङी प्रत्ययः तदन्तस्य अनेकाचः ह्रस्वः भवति। ह्रस्व विधायकम् एतसूत्रं ह्रस्वं करोति। यदा ब्राह्मणीतरा अतिशया ब्राह्मणी इति ब्राह्मणीतरा ब्राह्मणीतमा एवं अल्प अल्पा ब्राह्मणी इति ब्राह्मण रूपा ब्राह्मणी रूपा ब्राह्मणी कल्पा एवमेव चेलट इति प्रत्यय विषय ब्राह्मणी चेली इति ब्राह्मणी चेली ब्राह्मणी ब्रुवा इति ब्राह्मण ब्रुवा ब्राह्मणी गोत्रा इति ब्राह्मण गोत्र ब्राह्मणी गोत्र एवं ब्राह्मणी मता इत्थम् अत्र अग्रेपि एतस्य विषये विचारः वर्तते। यथा अत्र गोत्र विषये ब्राह्मणी गोत्रा मत विषये ब्राह्मणी मता हत विषये ब्राह्मणी हता घरूपकल्पाः प्रत्ययाः चेलडादीनि उत्तरपदानि अत्र गृह्यन्ते तेन ब्रुव इति शब्दः ब्रवीति इति ब्रुवः अत्र ब्रूय वक्तायां वाच इति धातोः अत्र अच प्रत्ययः भवति नन्दगिरिप्रजादिभ्यः ऋणिन्यतः इति सूत्रेण तेन अत्र ब्रुव इति शब्दः भवति। वच्यादेशे गुणश्च निपातनात् न भवति। अत्र ब्रू स्थाने यदा वच आदेशः भवति तर्हि गुणः निपातनात् अत्र न भवति। अत्र सूत्रे यत् लिखितम् अस्ति यत् ञो नेकाच ञः अनेकाचः ह्रस्वः भवति ङेः अपि ह्रस्वः भवति अनेकाचः दत्तावरा गुत्तातरा अत्र ञो नास्ति अर्थात् ङि प्रत्ययः नास्ति अत्र टाप् प्रत्ययः अतः ह्रस्वः न भवति। अनेकाचित् किं नद्याः शेषस्यान्यतरस्याम् एवं अग्रेपि अनेकाचः इति किं नद्याः शेषस्य अन्यतरस्याम् इति सिद्ध्यति। भाष्ये शुष्का इत्येव आमलिकी तरा आमल कुवली तरा अत्र कुवली शब्द आमलिकी शब्दः नित्य स्त्रीलिंगः अतः अत्र पुंवद्भावकार्यं न भवति इत्थमत्र चिन्तितं काशिका ग्रन्थे। अधुना वयम् एतत्सूत्रस्य भाष्यग्रन्थम् अवलोकयामः। भाष्यकारः एतद्विषये किं विचारयति सः कथयति अत्र ञोनेकाचो ह्रस्वः इत्यत्र ङि इति ग्रहणं वर्तते। ङीति इत्यस्य किं प्रयोजनमस्ति किमर्थं ङि इति ग्रहणं कृतं वर्तते ङि ग्रहणं किमर्थं तदा उच्यते अनेकाचः ह्रस्वः इति यति उच्यमाने खट्वातरा मालातरा अत्रापि प्राप्नुयात् तत्र न भवेत्
यतो खट्वा शब्दः माला शब्दः नित्य स्त्रीलिंगौ एतौ अथ च टाबन्तौ वर्तेते। ङी ञः इति पदस्य अभावे अत्र स्त्री प्रत्ययस्य सत्वात् खट्वा इत्यत्र माला इत्यत्र संप्रसारणं भवेत्। एतदर्थम् एतद् वर्तते। अग्रे तावत् उच्यते भवान् यत् प्रयोजनम् अत्र कथितवान् तत् प्रयोजनम् एतस्य न भवितुमर्हति, न तैतदस्ति प्रयोजनं भाषित पुंस्कात् इत्युच्यते। खट्वा शब्दः माला शब्दः नित्य स्त्रीलिंगः, भाषित पुंस्कः अस्त्येव नहि, तर्हि स्वतः अत्र पुंवद्भावः भावः किमर्थम् एतत् सूत्रङ्गी ग्रहणम् इति पुनः प्रश्नः भवति। एवमपि दत्तातरा गुप्तातरा अत्रापि प्राप्नोति। तदा उच्यते अत्रापि ह्रस्व अत्र आकारः वर्तते, ईतः इति वर्तते, ईकारः तत्र स्यात्। तर्हि तत्रापि उच्यते ईतः इति वर्तते। क्व वर्तते? प्रकृते। अस्मिन् प्रकृते तत्र प्रकृत स्वरूपं तत्र स्थापयति। अत्र स्वांगाच्चेतो मानिन इति, अत्र ग्रामीणतरः अत्र स्वांगाच्चेतः इत्यस्य विषयः वर्तते। अग्रे स्वांगाच्चेतो मानिन इति, अत्रापि ग्रामीणतरः सेनानीतरः अत्रापि प्राप्नोति। स्त्रियाम् इति वर्तते, स्त्रियाम् इत्यस्य अनुवृत्तिर्भवति, तेन अत्र न भवति। अत्र सेनानी इत्यत्र ग्रामीणी इत्यत्र यः ईकारः सः स्त्री प्रत्यय सनासिनी प्रापणे धातोः वर्तते। ग्राम नयति इति ग्रामणी, सेनां नयति सेनानी। अतिशयः ग्रामणी ग्रामणी इति ग्रामणीतरः, अतिशयः सेनानी इति सेनानीतरः। अतः अत्र पुंवद्भावः न भवति। एवमेव स्त्रियाम् इति वर्तते, स्त्रियामेव स्यात्। एवमपि ग्रामणीतरः सेनानीतरः अत्रापि प्राप्नोति। उच्यते अत्र न भवति, यः स्त्रियाः स्त्रियाम् इति वर्तते, अर्थात् स्त्रीत्वेन यः स्त्रियामेव वर्तते सः शब्दः अत्र ग्रह्यः। सेनानी ग्रामणी इत्यत्र तु स्त्रियः यथा ग्रहणं तथा पुरुषस्यापि ग्रहणं भवति। अत एव उच्यते अत्र स्त्रियः स्त्रियाम् इति वर्तते। शेषप्रकृत्यर्थं तत्र ङी ग्रहणं कर्तव्यं। शेषप्रकृत्यर्थं प्राप्त्यर्थं किमर्थं किं करणीयं? ङी ग्रहणं करणीयं। नद्याः शेषस्यान्यतरस्याम् इति, अत्र नद्याः शेषस्य अन्यतरस्याम् इति। तो एवं एतद् विषये उच्यते यत् शेषप्रकृत्यर्थं तत्र ङी ग्रहणं करणीयं। नद्याः शेषस्यान्यतरस्याम् इति। प्रश्नः भवति शेषः कः? शेषपदेन कस्य ग्रहणं? तदा उच्यते अङी च या नदी। अङ्यन्त शब्दः यथा नदी शब्दः वर्तते। ज्ञन्तं च यत् एकाच्, ज्ञन्तं तत्र एकाच् भवति, तत्र स्वाङ्गाच्चेत हि सूत्रस्य प्राप्तिरासीत्। किन्तु प्रश्नः भवति शेषप्रकृतं तर्हि ङी ग्रहणं कर्तव्यं नद्याः शेषान्यतरस्याम् इति। तर्हि शेषपदार्थः कः? उच्यते अङ्गी च या नदी, यः अङ्यन्त शब्दः, किन्तु नदी संज्ञा भवति, तत् अत्र गृह्यते ज्ञन्तं च यत् एकाच्। ज्ञन्तं यत् एकाच् तस्य ग्रहणम् अत्र भवति। एवं अत्र विषये आचार्यैः चिन्तितम्। अग्रे तावत् उच्यते अन्तरेणापि ङी ग्रहणं प्रक्लिप्तः शेषः। ङी ग्रहणमनापि अत्र शेषः स्वीकृतः। कथम्? ईतः इति वर्तते। अनीच्चया नदी ईदन्तं चापि यत् एकाच् इति अर्थः स्यात्। अनीच्चया नदी ईदन्तं तत्र विषये
तत्र विचारणाय अयं सिद्धान्तः स्वीकृतः शेषग्रहणं की शक्यम् अत्र पुनः उच्यते शेषग्रहणस्य आवश्यकता कथम् अविशेषेण घादिषु नद्याः अन्यतरस्यां ह्रस्वत्वम् इति उत्सर्गः नियमः अत्र प्रवर्तते तस्य अनेकाचः इति नित्यं ह्रस्वत्वम् अपवादः तस्मिन् नित्ये प्राप्ते उगितः विभाषेयम् आरभ्यते इति शास्त्रकारः प्रतिपादयति यद्येवं लक्ष्मीतरा तंत्रितरा इति न सिद्ध स्यात् तथा अनुकरणे तर्हि अस्माभिः तत्र अग्रे उच्यते इष्टमेव इतः संगृहीतम् इष्टस्यैव संग्रहणं भवति यथा लक्ष्मीतरा तंत्रीतरा इत्यत्र इत्येव भवितव्यम् एवं हि सौनागाः पठन्ति घादिषु नद्याः ह्रस्वत्वे कृद नद्याः प्रतिषेधः घादिषु नद्याः प्रतिषेधं प्रतिषेधग्रहणम् अत्र प्रवर्तेत अत एव अत्र इष्टमेव इतः संगृहीतं लक्ष्मीतरा तंत्रीतरा इत्येव भवितव्यम् एवं सौनगाः पठन्ति घादिषु यथा ह्रस्वत्वे तो एवं अत्र सौनागाः पठन्ति घादिषु नद्याः ह्रस्वत्वे कृत नद्याः प्रतिषेधः कृत संज्ञकः यः नदी संज्ञकः शब्दः तस्य प्रतिषेधः भवति इत्थम् एतस्यापि सूत्रस्य विषये अत्र सम्यक् विचारः अत्र कृतः भगवता भाष्यकारेण अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।